ओम नमो भगवते वासुदेवाय। अथ एकादशोऽध्यायः। शौनक उवाच अथे ममर्थं पृच्छामो भवन्तं बहुवित्तमं समस्ततन्त्रराद्धान्ते भवान् भागवत तत्त्ववित् तान्त्रिकाः परिचर्यायां केवलस्य श्रियः पतेः अङ्गोपाङ्गायुधाकल्पं कल्पयन्ति यथा च यैः तन्नो वर्णय भद्रं ते क्रियायोगं बुभुत्सतां येन क्रिया नैपुणेन मर्त्यो यायादमर्त्यतां। सूत उवाच नमस्कृत्य गुरून् वक्ष्ये विभूतीः वैष्णवीरपि याः प्रोक्ता वेदतन्त्राभ्यामाचार्यैः पद्मजादिभिः मायादीर्णवभिस्तत्त्वैः सविकारमयो विराट् निर्मितो दृश्यते यत्र सचित्के भुवनत्रयम् एतद्वै पौरुषं रूपं भूः पादौ द्यौः शिरोनभः नाभिः सूर्योऽक्षिणीनासे वायुः कर्णौ दिशः प्रभोः प्रजापतिः प्रजननम् अपानो मृत्युरीशितुः तद्बाहवो लोकपाला मनश्चन्द्रो भ्रुवौ यमः लज्जोत्तरोऽधरो लोभो दन्ता ज्योत्स्नास्मयो भ्रमः रोमाणि भूरुहा भूम्नो मेघाः पुरुषमूर्धजाः यावानयं वै पुरुषो यावत्या संस्थयामितः तावानसावपि महापुरुषो लोकसंस्थया कौस्तुभव्यपदेशेन स्वात्मज्योतिर्बिभर्त्यजः तत्प्रभाव्यापिनी साक्षाच्छ्रीवत्समुरसा विभुः स्वमायां वनमालाख्यां नानागुणमयीं दधत् वासच्छन्दोमयं पीतं ब्रह्मसूत्रं त्रिवृत्स्वरम् बिभर्ति सांघ्यं योगं च देवो मकरकुण्डले मौलिं पदं पारमेष्ठ्यं सर्वलोकाभयङ्करम् अव्याकृतमनन्ताख्यम् आसनं यदधिष्ठितः धर्मज्ञानादिभिर्युक्तं सत्त्वं पद्ममिहोच्यते ओजः सहोबलयुतं मुख्यतत्त्वं गदां दधत् अपां तत्त्वं दरवरं तेजस्तत्त्वं सुदर्शनम् नभो निभं नभस्तत्त्वम् असिं चर्मतमोमयं कालरूपं धनुःशार्ङ्गं तथा कर्ममयेषुधिम् इन्द्रियाणि शरानाहुः आकूतीरस्य स्यन्दनं तन्मात्राण्यस्याभिव्यक्तिं मुद्रयार्थक्रियात्मतां मण्डलं देवयजनं दीक्षा संस्कार आत्मनः परिचर्या भगवत आत्मनो दुरिदक्षयः भगवान् भगशब्दार्थं लीलाकमलमुद्वहन् धर्मं यशश्च भगवांश्चामरव्यजने अभजत् आतपत्रं तु वैकुण्ठं द्विजाधामाकुतो भयं त्रिवृद्वेदः सुपर्णाख्यो यज्ञं वहति पूरुषम् अनपायिनी भगवती श्रीः साक्षादात्मनोहरेः विश्वक्सेनस्तन्त्रमूर्तिः विदितः पार्षदाधिपः नन्दादयोऽष्टौ द्वास्थाश्च ते अणिमाद्या हरेर्गुणाः वासुदेवः सङ्कर्षणः प्रद्युम्नः पुरुषः स्वयम् अनिरुद्ध इति ब्रह्मन् मूर्तिव्यूहोऽभिधीयते स विश्वस्तैजसः प्राज्ञः तुरीय इति वृत्तिभिः अर्थेन्द्रियाशयज्ञानैः भगवान् परिभाव्यते अङ्गोपाङ्गायुधाकल्पैः भगवांस्तच्चतुष्टयम् बिभर्ति स्म चतुर्मूर्तिः भगवान् हरिरीश्वरः द्विजर्षभ स एष ब्रह्मयोनिः स्वयं दृक् स्वमहिमपरिपूर्णो मायया च स्वयैतत् सृजति हरति पादीत्याख्ययानावृताक्षः विवृत इव निरुक्तः तत्परैरात्मलभ्यः श्रीकृष्णा कृष्णसखवृष्णिर्षभावनिधृक् राजन्यवंशदहनानपवर्गवीद्य गोविन्द गोपवनिताव्रजभृत्यगीततीर्थश्रवः श्रवणमङ्गलपाहि भृत्यान् य इदं कल्य उत्थाय महापुरुषलक्षणं तच्चित्तः प्रयतो जप्त्वा ब्रह्मवेदगुहाशयं शौनक उवाच शुको यदाह भगवान् विष्णुराताय शृण्वते सौरोगणो मासि मासि नानावसति सप्तकः तेषां नामानि कर्माणि संयुक्तानामधीश्वरैः ब्रूहिणः श्रद्दधानानां व्यूहं सूर्यात्मनोहरेः सूत उवाच अनाद्यविद्यया विष्णोः आत्मनः सर्वदेहिनां निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते
एक एव हि लोकानां सूर्य आत्मादिगृद्धरिः सर्ववेदक्रियामूलं ऋषिभिः बहुधोदितः कालोदेशः क्रियाकर्ता करणं कार्यमागमः द्रव्यं फलमिति ब्रह्मन् नवधोक्तो अजया हरिः मध्वादिषु द्वादशसु भगवान् कालरूपधृक् लोकतन्त्राय चरति पृथग् द्वादशभिर्गणैः धाताकृतस्थलीहेतिः वासुकीरथकृन्मुने पुलस्त्यस्तुम्बुरिति मधुमासं नयन्त्यमी अद्यमापुलहोधौजाः प्रहेतिः पुञ्जिगस्थली नारदः कच्छनीरश्च नयन्त्येते स्म माधवं मित्रोऽत्रिः पौरुषेयोऽथ तक्षको मेनकाहहाः रथस्वन इति ह्येते शुक्रमासं नयन्त्यमी वसिष्ठो वरुणो रम्भासहजन्यस्तथाहुः शुक्रश्चित्रस्वनश्चैव शुचिमासं नयन्त्यमी इन्द्रो विश्वावसुः श्रोता एलापत्रस्तथाङ्गिराः प्रम्लोचा राक्षसो वद्यो न भोमासं नयन्त्यमी विवस्वानुग्रसेनश्च व्याघ्र आसारणो भृगुः अनुम्लोचा शङ्खपालो नभस्याख्यं नयन्त्यमी पूषा धनञ्जयो वातः सुषेणः सुरुजिस्तथा घृताची गौतमश्चेति तपोमासं नयन्त्यमी क्रतुर्वर्चा भरद्वाजः पर्जन्यः सेनजित्तथा विश्व ऐरावतश्चैव तपस्याख्यं नयन्त्यमी अथांशुः कश्यपस्तार्क्ष्यर्तसेनस्तथोर्वशी विद्युच्छत्रुर्महाशङ्खः सहोमासं नयन्त्यमी भगः स्फूर्जोरिष्टनेमिः ऊर्ण आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः पुष्यमासं नयन्त्यमी तुष्टा ऋचीकतनयः कम्बळश्च तिलोत्तमा ब्रह्मापेतोऽथ शतजिद्धृतराष्ट्र इषम्भराः विष्णुरश्वतरोरम्भा सूर्यवर्चाश्च सत्यजित् विश्वामित्रो मखापेत ऊर्जमासं नयन्त्यमी एता भगवतो विष्णोः आदित्यस्य विभूतयः स्मरतां सन्ध्ययोर्नृणां हरन्त्यम्भो दिने दिने द्वादशस्वपि मासेषु देवोऽसौ षड्भिरस्य वै चरन् समन्दात्तनुते परत्रेह च सन्मतिं सामर्गयजुर्भिः तल्लिङ्गैः ऋषयः संस्तुवन्त्यमुं गन्धर्वास्तं प्रगायन्ति नृत्यन्त्यप्सरसोऽग्रतः उन्नह्यन्ति रथं नागा ग्रामण्यो रथयोजकाः चोदयन्ति रथं पृष्ठे नैरृता बलशालिनः बालखिल्याः सहस्राणि षष्टिर्ब्रह्मर्षयोमलाः पुरतोऽभिमुखं यान्ति स्तुवन्ति स्तुतिभिर्विभुम् एवं ह्यनादिनिधनो भगवान् हरिरीश्वरः कल्पे कल्पे स्वमात्मानं व्यूह्य लोकानवत्यजः श्रीहरये नमः इति श्रीमद्भागवते महापुराणे द्वादशस्कन्धे आदित्यव्यूहविवरणं नाम एकादशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।